सर्वेभ्यः नमस्काराः। रामः गच्छति इति किञ्चित् वाक्यम्। अस्य अर्थं वयं सर्वे सरलतया झटिति जानीमः एव। किन्तु एतादृशशब्दसमूहेन अर्थावगमनस्य का प्रक्रिया इति कदापि भवन्तः चिन्तितवन्तो वा? गच्छति इति क्रियापदे गम् इति धातुः प्रकृतिः तिप्रत्ययश्च इति अंशद्वयं वर्तते। प्रकृत्यर्थः गमनं, प्रत्ययार्थश्च कृतिः। प्रकृत्यर्थस्य अनुकूलत्वसम्बन्धेन प्रत्ययार्थे अन्वयः। तथा च गच्छति इत्यस्मात् गमनानुकूला कृतिः इति बोधः सम्पन्नः। तादृशकृतेः आश्रयतासम्बन्धेन रामे अन्वयः। इत्थं गमनानुकूलकृत्याश्रयः रामः इति अस्माभिः अवगम्यते। एतादृशः अनुभवः इव शाब्दबोधः इति उच्यते। शाब्दबोधो नाम पदार्थसंसर्गविषयकं ज्ञानम् इति अर्थः। आगच्छन्तु, नैयायिकमतानुसारेण शाब्दबोधस्य परिचयं प्राप्तुम् अयम् अवसरः व्योमसंस्थया कल्पितः। सर्वेषां शास्त्राणाम् अध्ययने, भाष्यादीनां प्रौढग्रन्थानां च अध्ययने इदं ज्ञानम् अत्यन्तं सहकारी भविष्यति। धन्यवादाः।